भजे श्रीचक्रमध्यस्थां दक्षिणोत्तरयोः सदा श्यामा वार्ताळि संसेव्यां भवानीं ललिताम्बिकां। శ్రీమాత్రే నమః. ఆర్య ద్విశతి, దేవి సదనం. శృంగారవరణవర్య శోత్తరతः సకల విభుత సంసేవ్యం చింతామణిగణరచితం చింతాం దూరీకరోతు మే సదనం. మణిసదనశాలయోరధి మధ్యం దశతాళభూమిరుహదైర్ఘ్యः పర్ణైः సువర్ణవర్ణైర్యుక్తాం కాండైశ్చ యోజనోత్తుంగైः మృదులైస్తాళీ పంచక మానైర్మిళితాం చ కేసరకదంబైः సంతతగలితమరందశ్రోత్రో నిర్యన్మిళింగసందోహం. పాటీరపవన బాలక ధాటీ నిర్యత్పరాగపింజరితాం కలహంసీకుల కలకల కూలంకష నినద నిచయ కమనీయాం. పద్మాటవీ భజామహ పరిమళ కల్లోల పక్ష్మలోపాంతాం వలయితమూర్తిర్భగవాన్ వన్హి క్రోశోన్నతశ్చిరం పాయాత్. తత్రాధారే దేవ్యా పాత్రీరూపः ప్రభాకరः శ్రీమాన్ ద్వాదశకళా సమేతో ధ్వాంతర మమ బహుళమాంతరం భింజాత్. తస్మిన్ దినేశ పాత్రే తరంగితామోదమమృతమయమర్ఘ్యం చంద్రకళాత్మకమమృతం సాంద్రీకుర్యాదమందమానందం. అమృతే తస్మిన్నభితో విహరంత్యో వివిధమణితరణిభాజः షోడశకళాసుధాంసో శోకాదుత్తారయంతు మామనిశం. తత్రైవ విహృతిభాజో ధాతృముఖానాం చ కారణేశానాం సృష్ట్యాధిరూపికాస్తాశమయంత్వఖిలాः కళాశ్చ సంతాపం. కీనాశవరుణ కిన్నర రాజదిగంతేషు రత్నగేహస్య కలయామి తాన్యజస్రం కలయంత్మాయుష్యమర్ఘ్యపాత్రాణి. పాత్రస్కలస్య పురతः పద్మారమణ విధి పార్వతీశానాం భవనాని శర్మణేనో భవతు భవంతు భాసా ప్రదీపిత జగంతి. సదనస్యానలకోణే సతతం ప్రణమామి కుండమాగ్నేయం తత్ర స్థితం చ వహ్నిం తరళశిఖా జటిలమంబికా జనకం. తస్యాసురదిశి తాదృశ రత్నపరిస్ఫురిత రత్ననవకాఢ్యం చక్రాత్మకం శతాంగం శతయోజనమున్నతం భజే దివ్యం. తత్రైవ దిశి నిషణ్ణం తపనీయధ్వజ పరంపరాశ్లిష్టం రథమపరం చ భవాన్యా రచయామో మనసి రత్నమయచూడం. భవనస్య వాయుభాగే పరిష్కృతో వివిధ వైజయంతీభిः రచయతు ముదం రథేంద్రः సచివేశాన్యాः సమస్తవంజాయాः. కూర్మోధిహృదయమనిశం క్రోఢాస్యాయాः శతాంగమూర్ధవ్యం రుద్రదిశి రత్నధామ్నో రుచిర పతాకా ప్రపంచకంసుకితం. పరతో దేవి ధామ్నः ప్రణీతవాసాः మనుస్వరూపిణ్యः కుర్వంతు రశ్మిమాల అకృతయः కుశలాని దేవతా నిఖిలాः. ప్రాగ్ద్వారస్య భవానీ ధామ్నः పార్శ్వద్వయా రచితవాసే మాతంగీ కిటిముఖ్యా మణిసదనే మనసి భావయామి చిరం. योजनयुगलाभोगा तत्क्रोशपरिणाहयैव भित्त्या च चिन्तामणिगृहभूमिः जीयादाम्नायमयचतुर्द्वारा। द्वारे द्वारे धाम्नः पिण्डीभूता नवीनबिम्बाभाः विदधतु विपुलां कीर्तिं दिव्यां लौहित्यसिद्धयो देव्यः। मणिसदनस्यान्तरतो महनीये रत्नवेदिकामध्ये बिन्दुमयचक्रमीढे पीठानामुपरि विरचिता वासम्। चक्राणां सकलानां प्रथममधः सीमफलकवास्तव्याः अणिमादिसिद्धयो मामवन्तु देवी प्रभास्वरूपिण्यः। अणिमादिसिद्धिफलकस्योपरि हरिणां खण्डकृतचूडाः भद्रं पक्ष्मलयन्तु ब्राह्मी प्रमुखाश्च मातरोऽस्माकम्। तस्योपरि मणिफलके तारुण्योत्तुङ्गसीनकुचभाराः संक्षोभिणी प्रधाना भ्रान्तिं निद्रामयन्तु दशमुद्राः। फलकत्रयस्वरूपे पृथुले त्रैलोक्यमोहने चक्रे दीव्यन्तु प्रकटाख्यास्तासां कर्त्रीं च भगवती त्रिपुरा। तदुपरि विपुलेऽधिष्णे तरलदृशस्तरुणकोकनदभासः कामाकर्षिण्याख्याः कलये देवी कलाधरशिखण्डाः। सर्वाशा परिपूरक चक्रेऽस्मिन् गुप्तयोगिनी सेव्या त्रिपुरेशी मम दुरितं तुज्यात्कण्ठावलम्बिमणिहारा। तस्योपरि मणिपीठे ताम्राम्भोरुहदलप्रभाशोणाः ध्यायाम्यनङ्गकुसुमा प्रमुखा देवीश्च विधृतकूर्चासाः। संक्षोभकारकेऽस्मिन् चक्रे श्रीत्रिपुरसुन्दरी साक्षात् गोप्त्री गुप्ततराख्या गोपायतु मां कृपार्द्रया दृष्ट्या। संक्षोभिणी प्रधाना शक्तिस्तस्योर्ध्ववलयकृतवासाः आलोलनीलवेणीरन्तः कलयामि यौवनोन्मत्ताः। सौभाग्यदायकेऽस्मिन् चक्रे श्रीत्रिपुरवासिनी जीया शक्तिश्च सम्प्रदायाभिधा समस्ता प्रमोदयं त्वनिशम्। मणिपीठोपरि तासां महति चतुर्मस्तविसृते वलये सन्ततविरचितवासा शक्तिः कलयामि सर्वसिद्धिमुखाः। सर्वार्थसाधकाख्ये चक्रे मुष्मिन् समस्तफलदात्री त्रिपुरा श्रीर्मम कुशलं दिनतादुत्तीर्णयोगिनी सेव्या। तासां विलयस्योपरि धिष्ण्ये कौसुम्भकञ्चुकमनोज्ञाः सर्वज्ञाढ्या देव्यः सकला सम्पादयन्तु मम कीर्तिम्। चक्रे समस्तरक्षा करणाम्यस्मिन् समस्तजनसेव्यां मनसि विगर्भा सहितां मन्ये श्रीत्रिपुरमालिनीं देवीम्। सर्वज्ञा सदनोपरि चक्रे विपुले समाकलितगेहाः वन्दे वसिनी मुख्या शक्ति सिन्धूररेणुशोणरुचः। श्रीसर्वरोगहराख्ये चक्रेऽस्मिन् त्रिपुरपूर्विकां सिद्धां वन्दे रहस्य नाम्ना वेद्याभिः शक्तिभिः सदा सेव्याम्। वसिनी गृहोपरिष्टात् विंशतिहस्तोन्नते महापीठे शमयन्तु शत्रुवृन्दं शस्त्राण्यस्त्राणि चादिदं पच्योः। शस्त्रसदनोपरिष्टात् वलये बलवैरिरत्नसङ्घटिते कामेश्वरी प्रधाना कलये देवी समस्तजनवञ्जाः। चक्रेऽत्र सर्वसिद्धि प्रधनामणि सर्ववर्गफलधात्री त्रिपुराम्बावतु सततं परापररहस्ययोगिनी सेव्या। कामेश्वरी गृहोपरि वलये विविधमनुसम्प्रदायज्ञाः चत्वारो युगनाथा जयन्तु मित्रेश पूर्वका गुरवः। नाथभवनोपरिष्ठान् नानारत्नचयमेधुरे पीठे कामेश्याध्यानिच्छाः कलयन्तु मुदं त्रिधिस्वरूपिण्यः। नित्या सदनस्योपरि निर्मलमणिनिवह विरचिते धिष्णे कुशलं षडङ्गदेव्यः कलयन्तस्माकमुत्तरलनेत्राः। सदनस्योपरि तासां सर्वानन्दमयनामके बिन्दौ पञ्चब्रह्माकारं मञ्चं प्रणमामि मणिगणाकीर्णम्। परितो मणिमञ्चस्य प्रलम्बमाना नियन्त्रिता पाशैः मायामयी जवनिका मम दुरितं हरतु मे चकच्छाया। मञ्चस्योपरि लम्बन् मल्लीपुन्नागमल्लिकाभरितं हरिगोपमयवितानं हरतादाल्यस्य मनिशमस्माकम्। पर्यङ्कस्य भजामः पादान् बिम्बाम्बुदेन्दुहेमरुचः अजहरिरुद्रेशमया वनलासुरमारुतेशकोणस्तान्। फलकं सदाशिवमयं प्रणौमि सिन्धूररेणुकिरणाभम् आरभ्याङ्गेसीनां सदनां कलितं च रत्नसोपानम्। पट्टोपधानगण्डक चतुष्टयस्फुरितपाटलास्तरणं पर्यङ्कोपरि घटितं पातु चिरं हंसतूलशयनं नः। तस्योपरि निवसन्तं तारुण्यश्रीनिषेवितं सततम् आवृन्तपुल्लहल्लकमरीचिकापुञ्जमञ्जुलच्छायम्। सिन्धूरशोणवसनं सीतांशुस्तबकचुम्बितकिरीटं कुङ्कुमतिलकमनोहरकुटिलालिकहसितकुमुदबन्धुशिशुम्। पूर्णेन्दुबिम्बवदनं पुल्लसरोजातलोचनत्रितयं तरलापाङ्गतरङ्गित शपराङ्कनशास्त्रसम्प्रदायार्थम्। मणिमयकुण्डलपुष्यन् मरीचिकल्लोलमांसलकपोलं विद्रुमसहोदराधरविसृमरसुस्मितकिशोरसञ्चारम्। आमोदिकुसुमशेखर मानीलभ्रूलतायुग्ममनोज्ञं वीतीसौरभवीचि द्विगुणितवक्त्रारविन्दसौरभ्यम्। पाशाङ्कुशेक्षुचाप प्रसवसरस्फुरितकोमलकराब्जं काश्मीरपङ्किलाङ्गं कामेशं मनसि कुर्महे सततम्। तस्याङ्कभुवि निषणां तरुणकदम्बप्रसूनकिरणाभां सीतांशुकण्ठचूडां सीमन्तन्यस्तसौन्द्रसिन्दूराम्। कुङ्कुमललामभास्वा निटलां कुटिलतरचिल्लिकायुगलां नालीकतुल्यनयनां नासाञ्चलनटितमौक्तिकाभरणाम्। अङ्कुरितमन्दहासाम् अरुणाधरकान्तिविजितबिम्बाभां कस्तूरीमकरीयुतकपोलसङ्क्रान्तकनकताटङ्काम्। कर्पूरसान्द्रवीति कबलितवदनारविन्दकमनीयां कम्बुसहोदरकण्ठ प्रलम्बमानाश्च मौक्तिककलापाम्। कल्हारदामकोमल भुजयुलस्फुरितरत्नकेयूरां करपद्ममूलविलसत्काञ्चनमयकटकवलयसन्दोहाम्। पाणिच्यतुष्टयविलसत् पाशाङ्कुशपुण्ड्रचापपुष्पास्त्रां कूलङ्कषकुचशिखरां कुङ्कुमकर्धवितरत्नकूर्पासाम्। अणुदायादवलग्नाम् अम्बुदशोभास नाभिरोमलतां माणिक्यखचितकाञ्चीमरीचिकाकान्तमांसलनितम्बाम्। करबोरुकाण्डयुगलां जङ्घाजितकामजैत्रतूणीरां प्रपदपरिभूतकूर्मां पल्लवसच्चायपदयुगमनोज्ञाम्। कमलभवकञ्जलोचन किरीटरत्नां सुरञ्जितपदाब्जाम् उन्मस्तकामकम्पामुत्तरलापाङ्गपोषितानङ्गाम्। आदिमरसावलम्बाम् अविद्यं प्रथमोक्तिवल्लरीकलिकाम् आब्रह्मकीटजननीम् अन्तः कलयामि सुन्दरीमनिशम्। कामेशी स्तुतिः। कस्तु क्षितौ पटीया वस्तु स्तोतुं शिवाङ्कवास्तव्यम् अस्तु चिरन्तनसुकृतैः प्रस्तुतकाम्याय तन्मम पुरस्तात्। प्रभुसम्मितोक्तिगम्यं परमशिवोत्सङ्गतुङ्गपर्यङ्कं तेजः किञ्चन दिव्यं पुरतो मे भवतु पुण्ड्रकोदण्डम्। मधुरिमभरितसरासं मकरन्दस्पन्दिमार्गणोदारं कैरविटीविटचूडं कैवल्यास्तु किञ्चन महो नः। अक्षुद्रमिक्षुचापं परोक्षमवलग्नसीमनित्यक्षं क्षपयतु मे क्षेमेतरमुक्षरधप्रेमपक्ष्मलं तेजः। भृङ्गरुचिसङ्गरकरापाङ्गं शृङ्गारतुङ्गमरुणाङ्गं मङ्गलमभङ्गुरं मे घटयतु गङ्गाधराङ्ग सङ्गिमहः। प्रपदजितकूर्ममूर्मिल करुणं भर्मरुचि विर्मथनदेहं श्रितवर्ममर्म शम्भो किञ्चन नर्म मम शर्म निर्मातु। कालकुरलालिकालिम कन्दलविजिताळि विधृतमणिवाली मिलतु हृदि पुलिनजङ्घनं बहुलितगलगरळकेलि किमपि महः। कुङ्कुमतिलकितफाला कुरुविन्दच्छाय पाटलदुकूला करुणापयोधिवेला काचन चित्ते च कास्तु मे लीला। पुरन्धयरुचिवेण्यः पुलिनाभोगत्रपाकरश्रोण्यः जीयासुरिक्षुसान्यः काश्चन कामारिकेलिसाक्षिण्यः। तपनीयां सुखभांसि द्राक्षामाधुर्यनास्तिकवचांसि। కలిచన శుచం మహాంసి క్షపయంతు కపాలితోషితమనాంసి. అసితకచమాయతాక్షం కుసుమశరం కూలమద్వః కృపార్థం ఆదిమరసాదిదైవతమంతః కలయే హరాంకన్ వాసిమహః. కల్లోపాంతతరంగిత కటాక్ష నిశ్యంధి కంఠదగ్న కృపాం కామేశ్వరాంక నిలయాం కామపి విద్యాం పురాతనీం కలయే. అరవింద కాంచరుంతుద విలోదన ద్వంద్వ సుందర ముఖేందు ఛంద కందల మందిరమంతఃపురమైందు శేఖరం వందే. బింబని కురుంబడ డంబర విడంబ కచ్చాయమంబరవలగ్నం కంబుగలమంబుద కవచం బింబోకం కమపి చుంబతు మనో మే. కమపి రమణీయ రూపం కలయామ్యంతః కదంబ కుసుమాఢ్యం చంపక సురుచిరవేషై సంపాదిత కాంచలంకృత దిగంతం. శంపారుచిభరగర్హ సంపాదక కాంతి కవచిత దిగంతం సిద్ధాంతం నిగమానాం శుద్ధాంతం కమపి శూలినః కలయే. ఉజ్జద్ధినకరశోణాన్ ఉత్పలబంధుస్తనంధయా పీడాన్ కరకలిత పుండ్రచాపాన్ కలయే కానపి కపద్ధిన ప్రాణాన్. రసనాల సజ్జఘనయా రసనా జీవాతు చాపభాసురయా ఘ్రాణాయుష్కరశరయా ఘ్రాతం చిత్తం కయాపి వాసనయా. సరసిజ సహయుధ్వదృశ శంపాలతికాసనాభివిగ్రహయా భాసా కయాపి చేతో నాసామణిశోభివదనయా భరితం. నవయావకాభిసిచయా ద్వితయా గజయా నయా దయా పరయా ధృతయా మినీశకలయా ధియా కయాపి క్షతయా శతమయా హి వయం. అలమలమ కుసుమ బాణై బింబశోణైరపుండ్రకోదండై అకుముద బాంధవ చూడైరన్యైరిహ జగతి దైవతం మన్యైః. కువలయ సదృక్షనయనైః కులగిరికూటస్థబంధుకుచభారైः కరుణాస్పందికటాక్షై కవచిత చిత్తోస్మి కతిపయైః కుతుకైః. నత జన సులభాయ నమో నాళీకసనాభిలోచనాయ నమః నందితగిరీశాయ నమో మహసే నవనీపపాటలాయ నమః. కాదంబ కుసుమధామ్నే కాయఛాయా కణాయితార్ణ్యమ్నే సీమ్నే చిరంతన గిరాం భూమ్నే కస్మై చిదాదధే ప్రణతిం. కుటిలకబరీభరేభ్యః కుంకుమ పరబ్రహ్మచారి కిరణేభ్యః కూలంకషస్తనేభ్యః కూర్మః ప్రణతిం కులాద్రికుతుకేభ్యః. కోకనదశోణచరణాత్ కోమలకురలాలి విజిత శైవాలాత్ ఉత్పల సుగంధి నయనాత్ పురరీ కూర్మో న దేవతామన్యాం. ఆపాటలాధరాణాం ఆనీల స్నిగ్ధ భర్భరకచానాం ఆమ్నాయ జీవనానాం ఆకూతానాం హరస్య దాసోస్మి. పుంకిత విలాసహాసం స్ఫురితాసు పురాం హితాంక నిలయాసు మగ్నం మనోమదీయం కాస్వపి కామారి జీవనాడీషు. కవచం. లలితా పాతు శిరో మే లలాటమంబా చ మధుమతీ రూప भ्रूयुग्मं च भवानी पुष्पशरा पातु लोचनद्वन्द्वम्। पायानासां बाला सुभगा दन्ताश्च सुन्दरी जिह्वाम् अधरोष्टमादिशक्ति चक्रेशी पातु मे चिरं चिबुकम्। कामेश्वरी च कर्णौ कामाक्षी पातु गण्डयोर्युगलं शृङ्गारनायिका स्यात् वदनं सिंहासनेश्वरी च गलम्। स्कन्दप्रसूश्च पातु स्कन्धौ बाहू च पाटलाङ्गी मे पाटी च पद्मनिलया पायादनिशं नखावलिर्विजया। कोदण्डनी च वक्षः कुक्षिं चाव्यात्कुलाचलतनूजा कल्याणी च वलग्नं कटिं च पायात् कलाधरशिखण्डा। ऊरुद्वयं च पायात् उमा मृडानी च जानुनी रक्षेत् जङ्घे च षोडशी मे पायात् पादौ च पाशसृणिहस्ता। प्रातः पातु परा मां मध्याह्ने पातु मणिगृहाधीशा शर्वाण्यवतु च सायं पायाद्रात्रौ च भैरवी साक्षात्। भार्यां रक्षतु गौरी पायात् पुत्राश्च बिन्दुगृहपीठा श्रीविद्या च यशो मे शीलं चाव्याच्छिरं महाराज्ञी। पवनमयि पावकमयि क्षोणीमयि गगनमयि कृपीटमयि रविमयि शशिमयि दिग्मयि समयमयि प्राणमयि शिवे पाहि। कालिकपालिनि शूलिनि भैरवि मातङ्गि पञ्चमि त्रिपुरे वाग्देवी विन्ध्यवासिनि बाले भुवनेशि पालय चिरं माम्। अभिनवसिन्धूराभाम् अम्ब त्वां चिन्तयन्ति ये हृदये उपरि विपतन्ति तेषां तुलनयना कटाक्षकल्लोलाः। वर्गाष्टकमिलिताभिर्वसिनीमुख्याभिरावृतां शबरीं चिन्तयतां सितवर्णां वाचो निर्याञ्च यत्नतो वदनात्। कनकशलाका गौरीं कर्णाव्यालोलकुण्डलद्वितयां प्रहसितमुखीं च भवतीं ध्यायन्तो ये त एव भूधनधाः। शीर्षाम्भोरुहमध्ये शीतलपीयूषवर्षिणीं भवतीम् अनुदिनमनुचिन्तयताम् आयुष्यं भवति पुष्कलमवन्याम्। मधुरस्मितां मदारुण नयनां मातङ्गकुम्भवक्षोजां चन्द्रावतंसिनीं त्वां सविधे पश्यन्ति सुकृतिनः केचित्। फलश्रुति। ललितायास्तव रत्नं ललितपदाभिप्रणीतमार्याभिः प्रतिदिनमवनौ पठतां फलानि वक्तुं प्रगल्भिते सैव। ललितायास्तव रत्नं ललितपदाभिप्रणीतमार्याभिः प्रतिदिनमवनौ पठतां फलानि वक्तुं प्रगल्भिते सैव। आर्याद्विशति सम्पूर्णम्। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। శ్రీమాత్రే నమః. సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధికే శరణ్యే త్ర్యంబకే దేవి నారాయణి నమోస్తుతే. సర్వం శ్రీదేవి చరణారవిందార్పణమస్తు. ఓం శాంతి శాంతి శాంతి. హరి ఓం తత్సత్.